चण्डिका दृष्ट्वा तत् श्रीरामकृष्णं ज्यासुरेण पूजयामास धरणीं बालिकान्तरं तथा सिंहो मानदमादिभवान् घण्टासनेन तन्नामस्कां सुविधं तं भूपाविनाशाय भवासाय ब्रह्मेश तदेव विष्णुवाय ततो देवी दूतं गच्छामि भगवान् अमर सापोजाचमयत्र कात्यायनी सदा तथा प्रथम विराग्र सदस्यादष्टभिः भवर्सरुद्रास्ति वर्षासं देवे मुरायः सातां वैशाखं बाणपुरुषत्वादां यच्चेदासिलया साधना दुर्दासमिरुषि तस्याग्रस्ता काले सुनादा प्रदातां खड्वां सुस्तां प्रवीण स्वादां कमण्डल स्वास्य देवानदश ब्राह्मणि मासुनि देत्या देशंगान सत्या गोपनाम इंद्रिय कृपावादं सतो देवतां वेदरुदार्दाभ्यां हृदे रोदप्रवेशनः वैष्णवी समरेजन मुखे जगहे रक्तबीजशोणितं देवी सुरवचन बाणे रसे परवश्य वेद जगन्नाथ चामुंडा विष्णु सर्वात्मयि विश्वसमाधा नीरतिमयि पर बीज मात्रा तस्य हर्षमन्त्र वापावद जाने पर ऐसा मंत्र जातो नरता मदत ओम सदस्य मंत्र प्रण सावणी वर्त देवान में रक्त बीज मोक्षो नाम अस्मत् श्री दुर्गार्पणमस्तु। ओम ध्यानम बंधुक कांचन निभरुचिराक्षमाला पाशाकुशौ च वरदां निज बाहुदण्डै बिभ्राणमिन्दुशकलाभरणं त्रिनेत्र वरदाम्बिकेशमनिशं वपुराश्रयामि। ओम राजवाच। माख्याता भगवान भवधाम देवाचरतमान नवरतिबीजदासदं भूयचे चामं श्रोतव्रतिबीजे निवार्ते चकार शमयत् कर्मणि शमचादि गोपनानि शीलवा चकार गोपत्रं रतिबीज निवाते शुम्भासुर शुम्भचाते स्वन्यसु छाहवे चानिवार महासुर दिविलोक्यामशमधोदभेदावनि शुम्भोदमुख्यासुरसेनया तस्याकृता बीजेवादिवशमासुरातन्दुष्टपुटा क्रुद्धा देवाय वाचकं महावीर शुम्भो विश्ववृतः यतं चटिकां गोपदृत्वा युद्धं दोमान्त्रेभ्यो तद्युद्धमदेवासिदेवशुभशमयः सर्वशमदे पूर्णिके विश्वसदशिजातां जरान्तां चटिकाशु श्रुतकरैः ताड्यां शृङ्गेषु शस्त्रैरस्त्रैः निशितं खड्गं जर्मजादा सुब्रह्मणे मूर्तिसिंहं देवी भानुमतमं तटिते भाने देवी दृढवासमतमं निशम्भस्याशु चेद चर्वचापष्ट चन्द्रकां निश्चिन्य चर्मणि षड्गे शक्तिं चिक्षेपसोऽसुराधाम शिखरे गोपादमाधव निशुम्भोद शूलं जगादानवाय तमुष्टिपादेन देवतञ्चापचूर्णेन विद्यालगतां सोऽपि चक्षुषण्डिकामृतं सापि देवी शूलेन भिन्नमस्मद्वाग्रपरशुतमयतं आदिदेवी शिवाणुगिन पादितपुत्रि भूमनुष्यं शुम्भेनागतया शक्तिर्मुक्ता ज्वालाते बीजनाय जवनिकूटवसार्यन्तं हो गया सिंहनादेन शुम्भसर्वलोकत्रयान्तरं निर्गतनि स्वनं घोरं जीतवानिवनिवरे शुम्भमुदाञ्जनते शुम्भमुदात शुम्भत प्रहिताञ्जनचिचेश्वश्रेरुग्रशस्योतसदृशततजनिकाकृतश्वेलरामजिगानन्दं तततभयतो भूममुचितो निपादातदशो ततो शुम्भः सम्बलपतिजयतरामदकरं गजकाङ्गिरदेवीं कालं कृष्णदा पुनश्चिकृतो पवनमिदं दुर्जयसुरशिखरसनित्यसादयामशनिकां ततो भगवती क्रुद्ध्वा दुर्गा दुर्गादिनाशिचेतानि चक्रणशोसृशागाञ्चतान् केचे जोड़ने करता भवे हे वैकंठ खंड गणेश गणेश वेदान वगदा वचन चैतन्य सागर मुक्ति तापरे केचे में असुर केचे नष्टादि महादेव मुक्त्या चापरे काली शिव धूत प्रकरे ओम स्वस्ति मार्गणे प्रण सावणी के वरुण देवी माता निशुंभ मोक्षो नाम नमो श्री दुर्गा अर्पणमस्तु ध्यानम ओम उत्तप्त हे रुचिराम रविचंद्र नेत्रां धनुष्शरयुतां कुशपाशशूलां रम्ये भुजे चरतिं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि हृदयेन्दुलेखां। ॐ ऋषिरुवाच निशुम्भ्यं निहितं दृष्ट्वा भ्रातरं प्राणसंविदं हन्यमानबलं जैव शुम्भक्रोधवृद्धजबलबले पदुष्टे त्वन्मा दुर्गे कर्मावन्यासबलमासिद्धिमरणे देव्योवाच कैवं जगत्ते तृतीयकामं परपशे धातुष्मय्ये विष्णुमधिभूततस्मस्ता देव्य प्रमाणि प्रमुखालय तस्या देव्यद्रंशुं केवलदामिक देव्यवाच हुम्भूतभववीर्विर्दास्यधा तस्मय्ये केवलदिशामिष स्थिरो भव ऋषिर्वचतप्रदे युद्धं देव्यशुम्भस्य सर्वदेवा नमस्तुराणां च दारुणम् दिव्यान्यस्त्राणि प्रतिघातकर्तव्यमुक्तानि एतेन शास्त्राणि दिव्यानि परमेश्वरि बभञ्ज लीलेवोग्रहुङ्का जगत सावस्तमति बाबने जावन उद्वादवेग स्वर्गे प्रकाश स्वामी चरित भगवान सत्सत्सत्पादते ततो देवगण सर्वहर्षेण मानस भगो नियते तस्मिन् गन्धर्वलतं जगपादे दैवानि जगत शाप बहु पुण्य तदा पादा पुण्य पूर्व दिवाकरा शांता शांता जी ओम श्री मार्केट सावर्णिक मंत्र देवी महाविष्णु दशमोत्सव श्री दुर्गार्पणमस्तु ध्यानम बालर विद्युते बिंदु किरीटा तुंग कुचानयन ध्याय युग्मा स्मेर मुखिं वरदांकुश पाशा भेते करं प्रभजे भुवनेशे। वक्त्राब्ज देवी प्रपन्नाति हरे प्रसीद प्रसीद मातर्जगदोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमेश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका माहि स्वरूपेण यतस्थितासि अहं स्वरूप स्थित्या द्वयैता दाप्यायते कृत्स्नमलङ्घवीरे त्वं वैष्णवी शक्तिरानन्दवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवी समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतु विद्या समस्तास्तव देवी वेदा स्त्रिय समस्ता सकला जगत्सु त्वयैकया पूरितमं मयैत काव्ये स्तुति परापरोति सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी संस्थासति एका भवन्तु परमोदय सर्वस्य बुद्धिरूपेण जनसंते स्वर्गावर्गदे देवी नारायणी नमस्ते कलाकाशादिरूपेण प्रणप्रदायिनी विश्वस्य प्रदौ शक्ते नारायणी नमस्ते सर्वमङ्गलमङ्गले शिवे सर्वदशादिके शरणत्र्यम्बके गौरी नारायणी नमस्ते सृष्टिविनाशानां शक्तिभूतिसनातने गुणाश्रय गुणमये नारायणी नमस्ते शरणागत दीनार्थ परित्राणपरायणे सर्वस्यार्थ देवी नारायणी नमस्ते हंसिक्तिमानस्ते ब्रह्मणिरूपधारणे कौशामचरिके देवी नारायणी नमस्ते त्रिशूलचन्द्रायतने महाशिववाहिनी माहेश्वरी स्वरूपेण नारायणी नमस्ते मायूरकुकुरवृते महाशक्तिधरणे कौमारप्रस्थाने नारायणी नमस्ते शङ्खचक्रदाशाङ्गगृहीतपरमायिने प्रसिद्ध वैष्णवी रूपे नारायण नमस्ते गृहीतोग्र महाचक्र दशरथ वसुंधरे वरारूपेश्वरे नारायण नमस्ते त्रिसिंह रूपेण हंतुं विद्याकृतोत्तमे त्रिलोकत्राण सहिते नारायण नमस्ते किरीटिनि महावज्र सहस्रणे नोजले वीरेन्द्र प्राण हरे चेन्द्रे नारायण नमस्ते शिवदूति स्वरूपेण हतदति महाबले घोरूपे महारावे नारायण नमस्ते तंसाकराल वदने शिवमालाभूषणे चामुण्डे मुद्वन्दने नारायण नमस्ते लक्ष्मी महाविद्य षष्ठे सत्य पुष्य सुते ध्रुवे महारात्रि महाविद्य नारायण नमस्ते मेध सरस्वती वरे भूति बाहुतामसि नियते प्रसिद्धेशे नारायण नमस्ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भवस्त्राहिनो देवी दुर्गे देवी नमस्ते एतद्वदनं सौम्य लोचनतरे भूषितं यातु सर्भीदिवसगत्य नमस्ते द्वाराकलाल मत्युग्रम शेषा सुसूदनं त्रिशूलं पातु नो भीतिर्भद्रकाली नमस्ते हिरसिते तेजां स्वनेन पुर्या जगत् सा घण्टा पातु नो देवी पापी भरुस्तानि वा असुराश्रिवसा पुंचर्चित सकलज्वला शुभाय खड्गो भवतो चण्डिके त्वानुदावयाम् रोगान् शेषान् पहंसे दुष्टा रुष्टा तु कामान् सकलान् त्वामाश्रितानां विपनराणां त्वामाश्रिताया शयतां प्रयन्ति एतत्कृतं यत्कदनं धर्मं द्विषां देवी महासुराणां रूपैरनेकैर्बहुधा त्वमूर्तिं प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपे स्वादेषु वाक्येषु च का त्वधन्या ममत्वगर्ते धीमान्धकारे विभ्रमयते तदेव विश्वं रक्षांसि यत्रोग्रविशजनागा यत्र रयोदस्य बलानि यत्र दावानलो यत्र तथा मध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिकाधारयसि ते विश्वं विश्वेश वन्द्या भवति भवन्ति विश्वासया ये त्वयि भक्तिनम्रा देवी प्रसीद परिपालय नो निवेदे नित्यं यथा सुरवदा दुर्दैव संज्ञा पापा। पाकचरितां समोपसर्गां प्रणतानां प्रसिद्धत्वं देवी विश्वातिहारिणी त्रैलोक्यवासिनामेने लोकानां वरदा भव। देव्योवाच वरदाहं सुरगणावरं जनमनसेच्छदा तं प्रणद्धं प्रयच्छामि जगदामुपकारकं। देवावुचुः सर्वाबाधा प्रशमनं त्रैलोक्यस्य एवमेव त्वया कार्यमस्मद्वैरिविनाशनं। देव्योवाच वै वसुधेन्द्रे प्राप्ते अष्टाविंशतमे शुम्भानुशुम्भशैवान्यावत्पत्स्येते मासरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचरणिवासिनि पुनरपि रौद्रेण रूपेण पृथिवीतले अवतीर्णयिष्यामि वैप्रचित्तां सुदानवान् भक्षयन्ता च तानुग्रान् वैप्रचित्तान् मासरान् रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमा ततो मां देवता स्वर्गे मर्त्यलोके च मानवः स्तुवन्तो व्याहरिष्यन्ति श्रुतं रक्तदन्तिकां भूयश्च शतभाषिक्या मनावृश्यामनम्बसि मुनिभिः संसदा भूमौ समविष्यामि योनिजा ततः सत्येन नेत्राणां दृक्ष्यामि जन्मनि कीर्तयिष्यन्ति मनुजा सदाक्षीमिति मां ततः ततोऽहमखिलं लोकमात्मदेहसमद्वै भरिष्यामि सुरासाकैरावृष्य प्राणधारकैः शाकं प्रतिविख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गा देवीति विख्यातं तन्मे न भविष्यति। पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्पृश्यन्तान् भीमादेवीति विख्यातं तन्मे न भविष्यति। तदा रुगा त्रैलोक्ये महाबाधं करिष्यति तदाहं राम रामरूपं चित्वा शङ्के गणपतं ते लोकसिद्धार्थाय वधिष्यामि महासुरं रामनिति च मां लोकाः सदा स्तुष्यन्ति सर्वदा। इत्थं यदा यदा बाधा दानवोत्तभविष्यति तदा तदा धैर्यां करिष्यामि शक्यम्। ॐ स्वस्ति श्री मार्कण्डेय प्राण सावर्णिके ब्रह्मेन्द्र देवी महात्म्ये देव्यास्तुति नामैकादशोत्सव श्री दुर्गार्पणमस्तु। ध्यानम् ॐ विद्युदाम समप्रभा मृगपते स्कन्धस्थिता भीषणां कन्याभिकरवालखे कविलसत् हस्ताभिरासेवितां हस्तैश्चग्रगदासिकेन शापं गुणां तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ दिव्यवाच एवं नित्यं स्तुष्यते समाहिता तस्यां सकलां बाधां नाशयिष्यामि संशयं मधुकैटं नाशं च महिषासुरघातनं कीर्तिष्यन्ति ये तद्वद्वदं शुभशमयोः अष्टम्यां च चतुर्दश्यां नवम्यां च किञ्चित् श्रोष्यन्ति चैव ये भक्त्या मम महात्ममुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थान चापदा भविष्यति न दारिद्र्यं न च विश्वयोजनं शत्रुधनं भयं तस्य तस्यो भानराजदा न शत्रानलदयोगात् सम्भविष्यति तस्मान् महात्म्यं पठितव्यं समाहितैः श्रोतव्यं सदा भक्त्या परं स्वस्थ उपसर्गाशेषांसो महामारी समधवा तत्रात्मविदमुत्पादं महात्मं शमयन् मम यत् पठते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सानन्दं सर्वेषां बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वमय च चरितमुच्चारिष्यामि च जानता जानता वापि बलिपूजां तथा कृतं प्रतिशिष्यामि अहं विद्या बलि होमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्याममिदं महात्मं श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनदान सुदान्वितः मनुष्यमत्प्रसादेन भविष्यति संसा श्रुत्वा ममे तन्माहात्म्यं सदा ज्योतिर्भया शुभा पराक्रमं च युद्धेषु जायते निर्भयः भवान् रिपवः सञ्जयं यान्ति कल्याणं चोपदते नन्दते च कुलं पुंसां महात्म्यं शृण्वतां शान्तिक्रमे सर्वत्र धातुस्वप्रदर्शने ग्रहपीडासु चोग्रासु महात्म्यं शृणुयान् वा उपसर्गाश्वं यान्ति ग्रहपीडा च दारुणः दुःस्वप्नं च निवर्दृष्टं दुःस्वप्नं जायते बालग्रामे भूतानां बालानां शान्तिकारकं सङ्गातभेदे चरणां मेतिकरणमुत्तमं दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षो भूतपिशाचानां पर्णादेवनाशनं सर्वमयितन् महात्मं सन्निधिकारकं पशुपुष्पार्घधूपैः च गन्धदीपैः तदोत्तमैः विप्राणां भोजने होमे भोगिने रहनिशम् अन्ये च विधैर्भोगे प्रदानिर्वत्सरेण्या प्रीतिर्मे क्रियते सास्मि सकलसुचरिते श्रुते श्रुतमर्दि पापानिधारोग्यं रेचति रक्षां करोति भूतेभ्यो जन्मनां कर्तनं मम युद्धेषु चरितं यन्मे दुष्टते निमरणं तस्मिन् श्रुते वैरतं भयं पुंसां न जायते युष्माक्षतो याच ब्रह्म शिवे कृताः ब्रह्मणा च कृतास्तास्तु। प्रचतुष्वामदे अरण्य प्रान्तरेवापि दावाग्नि परिवार्ता दस्युभिर्वा विदाशून्य गृहीतो वा शत्रुभिः सिंह व्याघ्रानो यादव वा वने वा वनस्पतिः नरककुलेन जाग्यब्दो बद्यो बन्धुतो विवा आगुणतो वातेनस्ता बोधे महानवे पतत्सोच्चापि शस्त्रेषु संग्रामे विषधारुणे सर्वबाधासु घोरासु वेदना विषतो विवा स्मरणमेतच्चरितं नरं चिरसङ्गणा मम प्रवाद सिंहादसव वृणस्ता दूरादे बलायते स्मृत चरितं मम श्रीशिरोवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रे पादर्धियत तेऽपि देवा निरतङ्का स्वाधिकरण धापुरा एकवागुजा सर्वे चक्रविनीतार्य नृत्या च देव्या निहते शुम्भे देवभूयते जगद्विध्वंसने तस्मिन् मोघे दुर्विक्रमे निशुम्भे च महावीर शेषा पातालमाययोः एवं भगवती देवी सा नित्या विपुना संभूय कुरुते भूपा जगद परिपालनं तै तन्मयते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञान दुष्टार्थे प्रचले व्याप्तं तैतत् सकलं ब्रह्माण्डं मनोजेश्वरा महाकाल्या महाकाले महामारी स्वरूप्या सैव काले महामारी सैव सैव भूतजा श्रीं करोति भूतानां सैव काले सनातने भावकाले अनणां सैव लक्ष्मी वृद्धि प्रदाग्रहे सैव भावे तदा लक्ष्मी विनाशाय उपजायते सदा संपूजिता पुष्पैर् धूपगन्धादिभिस्ता तदा ते विद्वं पुत्रां च मतिं धर्मे गतिं शुभाम्। ॐ स्वस्ति श्रीमार्कण्डे प्राणे सावर्णिकवनन्त देवी माते फलश्रुति नाम दासोत्सव श्री दुर्गार्पणमस्तु। ध्यानम् ॐ बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीतिर्धारयन्तीं शिवां भजे। ॐ ऋषिरुवाच एतत् गतं भूपदेवी मातमुत्तमम् एवं प्रभावत् सा देवी एतं धारयति जगत् विद्या तदैव क्रियते भगवती सुमाया तया त्वमेष वैश्यचरितदिवानि विघ्ना मोह्यन्ते मोहिता च मोहिवशनि चापरे तामुपैमा राजशरणं परमेश्वरीम् आराधासे वृणां भोगस्वर्गाभगदा मार्कण्डेवाच एतत् सवच श्रुत्वा सुरदा शरणादिवा प्रणिपद्यमाभागं तं ऋषिं सिद्धपदं निर्गुणतिमत्तेन राजा परिणेन च जगाम तपसी स च विश्वमहामुने चन्द्रसेनाथ बम्बा दन्दी पुणिसन्दा स च वैश्य देवी देवी सुखदं मनोजम तौ तस्मै पुणे दिव्या कृत्वा भूति महिमयं प्रणाम च कृतस्तस्या पुष्पधूपाग्नितर्पणैः निराहारदाहार धर्मस्कुसमाहितौ नतदुस्तौ बलिञ्चैव निजगात्रा श्रीगोचरम् एवं समारयस्त्रोस्त्रीभिर्वर्षितात्मनः परितुजा जगद्धाते प्रतिञ्च प्राचण्डिकः देव्योवाच यत्प्रत्यये त्वया भूपा त्वया च करुणन्दना मत्तत्प्राप्यतां सर्वं प्रतिष्ठा ततो विप्रेणिवो राज्यमभ्रंश जन्मनि अत्र जनजं राज्यं शत्रुबलं बलं सोऽपि पश्यति ज्ञानमवरेणिर्मानसा ममेतमति प्राज्ञ संक्षिकारकं दिव्युवाच स्वल्पैरव भिन्नपदे स्वराज्यं प्राप्स्यते भवान् अत्वारि पुरस्कृतं तव तत्र भविष्यति मृतस्य भूय सम्प्राप्य जन्मदेवाद्वसद सावर्णिको नाम मनुर्भवान् भवि भविष्यति पश्यवरतो आयश्च वरस्मति वाञ्छिता तं प्रच्छामि संसिते तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथा बलशितं विनं बभूवान्तर्ता सद्यो भक्त्या ताभां विशुदा एवं देव्या वरं लब्धा सुरतक्षत्रियशव सूर्याजन्म समासाद सावणे भवतामनः एवं देव्या वरं लब्धा सुरतक्षत्रियशव सूर्याजन्म समासाद सावणे भवतामनः। क्लीं ॐ स्वस्ति श्री मार्कण्डेय प्राण सावणे गौणन्द्र देवान् सुरतवैश्योर्प्रधानं नाम त्रयोदशोत्सव श्री दुर्गार्पणमस्तु। ॐ नमः चण्डिकायै। ॐ प्रथम चरित्र ब्रह्मर्षि महाकाल देवता गायत्री छन्दानंदा शक्तिका बीजं तत्त्वं स्वरूपं श्री महाकाले विद्यते प्रथम चरित्र विनियोगः ध्यानम्। ॐ खड्गां चाग्रगदेषु चाप परिघां शूलभूषणीं शिरा शङ्खां सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्माद्युतिमास्यपाददशकां सेवे महाकालिकां यामास्तौमपि ते हरौ कमलजो हन्तुं मधुं कैरवम्। ॐ नमः चण्डिकाय। ॐ मयि मार्कण्डेय वाच। सावर्णि सूर्यतनयो यो मनोगतिदशम विशामे तद्बद्धिमिस्त्रात् गतो मम महामानुभाविरेधावर्वन्द्रादिव स बहुमा भागसावर्णितनयो रमे स्वारोचिषेन्द्रे पूर्वं चैत्रवर्षमध्वा सुहृदोनां राजावत् समस्तो श्रुतिमण्डले तस्य बालत सम्यक् प्रजा पुत्राणि भवन्स भवशत्रव भूपा कुला विध्वंसनस्ता तस्य तैर्वद्युद्ध मतिप्रलुदण्डिनः न्यूनैर्युद्धे कुला विध्वंसृजिता ततः परमायातो निजदशाधिभवत् आक्रान्तसमाभागा चरिता प्रबलारिवि अमात्यैर्बलिभिर्दुष्टे दुर्बलस्य च मुद्रात्मे कोशो बलमजावृतं तत्रापि सुवृतता ततो मृगया भजन्त स्वामी भवति एकाकी हयपारुयजगामगहनमवनम् तत्र समद्राचिदिवसमेधसा प्रशान्तशबदा किरणमनिशोभशोभितं तस्थौकचित्सकालं च मन्नादेव सदिवदा इदचेतस्य भजनतस्मिन् मुनिवराश्रमे सोचिन्त्य तदा तत्र मत्तक्षेत्रं मत्पूर्वै पादितं पूर्वम् मया हीनं गुरुमिदं मद्वृत्तैस्तैर्सर्वृत्ते धर्मतः पालितेन वा न जाने सप्रधानो मे शूरस्ति सदा मदा अहं वैरिवशं यादाव कान्भोगान् वसते ये मानवता नित्यं साधनभोजनहीनं वृत्तिं ध्रुवं कुर्वन्त्यन्यमहिवृताम् असमग्वशीलस्ते कुर्वद्भिसतं व्ययाम् स्वजिता स्वदुःखेन क्षं घोषो गमिष्यति एतच्चान्याच्च असनं चिन्तयामास पार्थो तत्पराशमाभ्यासे वैषम्यिकं तदस स पृष्ठतेन गतं भवतु चाग्नित्रका ससुखयुक्ष्मार्थं धर्मणाय रजसे इत्यागणस्य तस्य भूपते प्रणयोदितं प्रत्युवाच तं वैश्य प्रश्यावर्तो निपं वैश्य उवाच समाधिर्न वैश्यमुत्पन्नो धरणामकुले पुत्रधारिणतच धर्मोपादसाधिविद्भिरिनश धरणधारि पुत्रराधामेधं परमागतो दुःखेन जातबन्धविद्वन्मविपुत्रान् किं नु तेषां क्षेमक्षेमं किं सामर्थ्यं कथं ते किं सद्विदा दुर्दा किं सुधा राजोवाचैर्नतोवान् वैश्यवाच्यमेतदा प्रावानस्मकं किं कर्म बध्नाति मम निष्णामना ये सदृशपतिस्नेहं धर्मपतिर्डाकृतापतिश्वरहार्दं जहादितिशेमणः किमिदन्नामि जानं जानं मामदेवतप्रियं प्रणोचितं गुणेषु वन्दुषु प्रतिविश्वासं जायते करोमि किं यन्नमनतेषु प्रतिसुन्दशनं जार्कणिवच तद्वदितो विप्रतं मुनिसमस्तो राजोवाच ज्ञानमस्ते समस्तस्य ब्रह्मवाच त्वं स्वाहा त्वं सुधा त्वं नष्टकार सुरात्मक सुधा त्वं चरित्रे निरामत्रात्मक आत्मात्रात्मक त्वं सन्ध्यासा त्वं देवशरणी प्रातः तारदेव शोभते सुजित जगत् त्वेत भारत देवदोष सर्वदा महामोहाचवति महादेवी महासुरी सर्वसुगुणत्रय भावने परमेश्वरी। यच्च किंचित् क्वचित् वस्तु सदसद्भाग्यात्मकः सर्वशाश्वतेषात्मसंस्था शक्तिमान है सात ऋषिरुवाच एवं श्रीभगवानुवाच श्रीदुर्गार्पणमस्तु। ओम मध्यम चरित्रस्य विष्णु ऋषिः महालक्ष्मण देवता उष्णिं छन्द शाकंभरी शक्ति दुर्गा बीजं वायुसत्तं ईश्वर वेद स्वरूपं श्री महालक्ष्मण देवता मध्यम चरित्र जपे विनियोग। अक्षसपरशृङ्गदेशु कुलिशां पद्मान्दनोष्कुण्डिकां दण्डां शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलां पाशसुदक्षिणे च दधति हस्ते प्रसन्नाननां सेवे सैरिवमर्दिनि महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमं दशतं पुरा महिषासुरनदिवे देवानां च पुरन्दरे तत्रासुरे महावीरदेवसैन्यं प्रजा पराजितं जित्वा सकलान् देवान् इन्द्रोन्मेषासुरान् तदा पराजिता देवा पद्मयोनि प्रजापतिं पुरस्कृतकृतासुरते सुगणतजौ यथा वृद्धं देवो सदन महिषासुरचेष्टं कृतजाकृतियामासुरदेवाभिभविस्तरं सूर्येन्द्राग्नेर्लिन्दूनां वरुणस्य च तेषां चाधिकारान् स स्वमेवाधितिष्ठति। सर्गनिराकृता सर्वे तेन देवगणा वयवचनितामर्त्या महिषेण दुरात्मना एतद्भगतं सर्वं राविशेषितं शरणवरुणास्मदसविचिन्तिताम् इत्थं निशम्य देवानुजांसि मधुसूदनशकारकोपं शम्भुशभुगुडिकुटिलानां ततो दिगो पूर्णशग्नो वदना तदा शक्रामन्ते च ब्रह्मणशङ्करस्य अन्येषां च देवानां शङ्करादीनां शरीरतः निर्गतं सुमहो तेजत जेज्ञां समगच्छत अतिदेश गूढं ज्वलन्तमि पर्वतं तितिरिषुस्य सुरासुरज्वालाभिवर्तिगन्धम् अतुलं तत्र तत्तेजस्तं सरेशम् एकस्तं तद्भुन्नानि व्याप्तलोकाद्रयदुच्छामं तेजस्तेन जातर्मकं यामे चावङ्गेशा भावो स्मृतिसा सौम्यनित्ययोर्यग्ममदं चन्द्रचाभवद्वरुणिचगौरु ऋतम्बस्ते सा भवकरुणते सा पादपदन्तकुलकृते सा वसनां चकारुकुलगौरणजनास्या तस्या सन्ता सम्बोधा प्राजपते सा नयनदृतं जगे तदा भावते सा ध्रुवसन्देवस्ते च श्रवणमस्य अन्येषां चैव देवानां तपो तेषां शिवा समस्तदेवानां तेजरासमध्वान् तां विलोक्य मुदं प्रापुर्यमरमैषार्था शूलं शूलादेन श्रेष्ठ कृष्ण समत्पाद सुजगत शङ्कं जगवर्ण शक्तिं ददति देवदासनामार्तोत्माचापानपणितश्रुति वज्रमेन्द्रः समत्पाद कुलिशाधमराधिपादतसे सहस्राजघण्टामेरपदध्वजा कालदण्डादिमोदण्डपाशं चाममुदिर्तो प्रजापति श्यामानां ततो ब्रह्मा कमण्डलं समस्तरोम गोपेश्वरि चरस्मिन् दिवाकराकलचितवान् कटं दशा चर्मचर्निर्मलं जिरोदाचामलं भारमजयचिताम्बरेश्वरमृतादिव्यं कुण्डलिखड्गानि च आदशनर्दाशोर्के जुरान् सर्वाभूषणविलोकतोदकैविकप्रथम अङ्गुलीकृतानि समस्ता सुबलिषु विश्वकर्मा तस्य पुरुषं जाति निर्मा आषाढनिकरूपं वेदं चितश्रमलां शिरसृजापराम् अददा जलदे तस्य पंकजं जादिशो नववर्मानं संयोजनानि विधानचितावशनं सूर्यपानपादनदादिव शीर्षे सर्वनागेशमाणि विविधं जागृतं तस्य तदेव प्रतिमिवां तम्यधावद तं शब्दमशेषसुरेर्वतः तत्सदसुरेमिश्राव्याप्तलोकत्रयं दिशा पादाग्रान्तोलिताम्बरान्तशोभिताशेष पादारान्तरुजासनिसरेणतां दिशो विसदृढसमन्तद्व्यवसंस्थां तदा प्रभवृते योधं दया देव्या सुरद्विषां सहस्रबहुधामुदेरादिविघ्नमहिषासुसेनानिशिशुरागमन्द्रयुधे चामरचैन्यशूरकुलान्विता मधुयावाभिवाम्यं मया दुहते त्रैव सन्ध्यासु देवता शीर्वाचेवता समत्पद सारुणान्तं मासुरपादिनकं खण्डेश सुरेण नमताढ्य तत्सोऽभिपदाक्रं तस्यादिवकातदेवासिदेव्यां हिरण्यसम्प्रदः दोहाकृतां सर्वं दैत्यसैन्यं नराशदन् प्रहर्षं च तुष्टुवस्तां सुरादेवीं सा दिव्यैर्महर्षिभिः दुर्गार्पणमस्तु। ध्यानम् ॐ कालाभ्राभां कटाक्षैरलि कुलभयदां मौलिपदेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करे रुद्वहन्ति त्रिनेत्रा सिंहस्कन्धाधिरूढा त्रिभुवनमखिलं तेजसा पूरयन्ति ध्याये दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सेतिकामे। ॐ ऋषिर्वाच शक्रादय सुरगणानि ते दिवि तस्मिन् दुरात्मनि सुरारि बले च देव्या तां तुष्टुः प्रणतिनम्रशिरो आग्नेयगुरुगमचारुदेव्या देव्या ददान्तमिदं जगदात्मशक्त्या विशेषदेव गणशान्तिसमूहमूढ तामम्बिकामखिल देव महर्षि पूजा भक्त्यानतामविदधातु शुभानि यस्या प्रभावमतुलं भगवाननन्दो ब्रह्माराजनैव तुमलं बलं च सा चण्डिकाखिल जगत् परिपालनाय नाशाय चाशुभभयस्मृतिं करोतु। या श्री स्वयं सुकृतिना भवनेश्वलक्ष्मी पापात्मनां कृतनिरामृदयेषु बुद्धि श्रद्धा सदा कुलजनां प्रभवस्य लज्जां तां परिपालय देवी विश्व। किं वर्णयाम तव रूपमचिन्त्यमेत किं चादिवीर्यमसुरक्षयकारि भूरि किं चावेषु चरितानि तवाद्भुतानि सर्वेषु देवसुरदेवगणादिकेषु हेतु समान्त जगदां त्रिगुणापि दोष नाज्ञायसे हर्यदादिभिरप्यपारं सर्वासयाखिलमिदं जगदंशभूतमव्याकृता हि परमा प्रकृतिः सुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणः च तृप्तिहेतु रुच्छायसे त्वमदये स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वमभ्यस्यसेषु नियतेन्द्रियतत्त्वसारे मोक्षादिभिर्मुनिभिरस्तसमस्तदोषे वेद्यासि सा भगवती परमाहि देवी शब्दात्मिका सुविमल यजुषां निदान मुद्गीतरागपदपाठवतां देवी दये भगवती भवभावनाय वार्ता च सर्वजगतां परमार्थिहन्ते मेधासि देवी विनिधाकलशास्त्रसार दुर्गा सुदुर्गभवसागरदूरसङ्ग श्रीकैटवारि हृदयैकवृताधिवास गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनगौतमकान्तिकान्त अत्यद्भुतं प्रदेतमातरुषा यथापि दृष्ट्वा तु देवि कुपितं कुकुटीकराल मोद्याचशाङ्कसदृशछवियन्न सद्य प्राणान्मुमोच महेश तदतीव चित्रं एजीव्यते गोपितान्तकदर्शनेन देवी प्रसीद परमा भवती ममाय ज्ञातमेतद्गुणैव यदा समेत नीतं बलं सुविपुल महिषासुरस ते सम्मता जनपदे शोधनानि तेषां यशांसि न जसीदति धर्मवर्ग तन्यास एव निवृतात्मज भृत्यधारा येषां सदा विदयदा भवति धर्म्याणि देवि सकलानि सदैव कर्माण्यन्दादिदा प्रतिदिनं सुकृति करोति स्वर्गं प्रयान्ति च ततो भवति प्रसाद लोकत्रये विवरदाननु देवि देव दुर्गे स्मृता हरसुभिमशेष जन्तो स्वस्ति स्मृता मुनिमदेव शुभं ददासि दारिद्र्यदुर्भयारिणिवादुदन्या सर्वोपकार करणाय सदा चेता एभिर्हतै जगदुपैति सुखं दधैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राम मृत्युमधिगम्य दिवं प्रयान्तो माद्वेति नो नमैतान् विनिहन्तु दृष्ट्वैव किं न भवति प्रकरोति भस्मं सर्वासुरान् ऋषयत्रैनोषि शस्त्रं लोकान् प्रयान्तु नृपगोपी शस्त्रभूता एतं मतिर्भवति प्रवृतेति साधु खड्गप्रभानिकरविस्फुरणे चतुर्गे शूलाग्रकान्तिनिवहेन दिशोऽसुराणां यन्नागता विलयमंशुमदिन्दुखण्ड योग्याननं तव विलोकयतां भजेत दुर्वृत्तवेन शमनं नवरविशीलं रूपं तदैतव विचिन्त्यमतुल्यमन्ये धीरं जयन्त्रितदेव पराक्रमाण भैरेष्वपि प्रकटितैव तया त्वयेतं केनोपमा भवतु तेस्य पराक्रमस्य रूपं यशात्रवयकार्यतिहारि कुत्राचिते कृपा समरणे चोरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रये त्रैलोक्यमेतदखिलं रिपुनाशनेन साधं दया समरमूर्धनि देवि यत्त्वा नीतादिवं रिपुगणामयमव्यभास अस्माकमुन्मदसुरारिभवं नमस्ते। शूलेन वायनो देवी पाई खड्गेन चाम्बिके घंटा स्वर्ण पाई जप जप श्रेण जप राजा प्रजपति जप जटिके दक्षिणे ब्राह्मणात्म शूल सूत्र सबदेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्यं श्रद्धे यानि च तद् घोराणि ते रक्षास्मस्तभं खड्ग शूलगदादि यानि च शरणदेम्बिके करबल्लभ संगीत ते अस्मान् सर्वदा ऋषिर्वाच एवं स्वरसुरेण दिव्य कुसुमेन तन्मयि अजिराजकां धात्रि भारतरलेभे वैदा समस्तरस्य दिव्य धूपे तदोपिता पराभजा सुमि समस्तान् प्रणतान् देवीवाच प्रेतामृत जासर्वितस्मदु विमाजितं देवौजुः भगवता एवं सर्वं किं विशेषते इदं एतत् अस्माकं शास्त्र यदि चापि हृदयस्त्वया अस्माकं वैशेषुरे ऋषिरुवाच पितृजाता देवचेतोदितात्मना तदिक्त्वा भद्रकालिवान्तरदानुवा इन्द्रगतं भूपसम्भूता सदापुरा देवी देवशरीरव जगद्देशनी पुनश्चोर्दया सा समर्था भवत् पदादुषदैत्यां तथा षोडशमयो राजनाजलोकनं देवा शकरसुदीनां चतुर्दोषो श्रीदुर्गार्पणमस्तु विनियोगः। ओम अस्य श्री उत्तर चन्द्रस्य रुद्रश्री मासुर देवता भीमा शक्ति ब्राह्मणी बीजं सूर्यततं सामवेद सर्वं महासुरतिते उत्तर चित्पाठे विनियोगः। ध्यानम् ओम घंटाशूललानिशङ्गमुसले चक्रधनो सायकं हस्ताब्जे ददतीं गणान्तविलस शीतांशुतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतां माधारभूतां पूर्वामध्वसरस्वतीमनुभजे कुम्भादिदैत्यादिनीम्। ओम क्लीं श्रीभाजपुराशुं शुम्भाभ्यामसराभ्यामसीपतेः त्रैलोक्यमिकभागशदात्मफलास्यात्याभिसृतां तदधिकारदेवोगोभिर्मध्याभिषेक्रातिवर्णस्य च ताभ्यवरणिं शकृतवणिकर्मजातदेवनुदाभ्रष्टाचपराजितात्राधिकारदासाभ्यां सर्विनाकृता महासराभिरामदेवसुन्दरं। समुदीरणेन वृद्धिं प्रयाति सकलेषु मखेषु देवी शिवये त्रिगणसजतीर्तिहेतु वृक्षायते कमलये देवी सर्वभूतेषु विष्णुमाय सुमित्रा नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु सुनिद्रा नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपणसंस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दुष्टारूपणसंस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपणसंस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपणसंस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपणसंस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपणसंस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपणसंस्था नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपणसंस्था नमस्तस्यै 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 नमो समुदीरणेन वृद्धिं प्रयाति सकलेषु मखेषु देवी शिवये त्रिगणसजतीर्तिहेतु वृक्षायसे कमलये या मुक्तिहेतुरविजु कृष्ण नमस्तस्यै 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 नमो नमः। सासुरी एवं समधियुक्तानां देवानन्तर पार्वती सा महाराज नैवदात्र गोचिद्रगो देशं दायतां दाभ्यासौ देवगतां चासुरेश्वरजिनतमति चारमागि देवति देवति साधु श्रद्धेन्द्र पदां भवन्त सुमरति यानि रत्नानि मणियोगेश्वरि वैभवतिलोकितमस्तानि समृतं भान्ते गृहे रामसमानितो विजृतं पुरन्दरा आर्यादरो जायन्ते भोजे समाह्य इमानां युक्तमितश्रुते गणेशरत्नमति व्यारितसरदासिर्गतिजो विधिरेश महासमस्वानितदायेश्वरादिजगदासिजाधीर्मालप्रापय छत्रं देवारुणां गेगजनसविधिशतदानितमरो य पुरः प्रजापदे प्रतिग्रन्थानां श्रीकृष्णदयार्तामपाशराजभातस्तपरिग्रहे निशुम्भस्यातिजादाशासमसर्धातस्त्वापनिपतितोतपं ऋषिवाचा। किं संग्रामे ओम नागाधीश्वर विश्वरामणिपनो। सुररत्नावली भास्वदेहलतां दिवाकरनिभां नेत्रत्रयोद्भासितां मालाकुम्भकपालनीरजकरां चन्द्रादचूडां परां सर्वागेश्वरभैरवाङ्कनिलयां पद्मावतीं चिन्तये। ऋषिरुवाच इत्याकर्मजो देव्यासतुतुमस्फूर्तसमसमागमते राजा यविस्तरात् यस्य तस्य धूम्रलोचनाशु त्वं स्वसेन परिवारितः तेन करुणा देव्यासो नदेगोभ्यासो धर्मस्रं देव्या दीयतम धर्मलोचनं बलं जयजयं कृतं देवी करुणा सूर्यउदितपदशुम्रपदप्रदातरवगभ्यं हे चण्ड हे पुण्य हे बलेर्भवि पड्वादत्तगजगत्वासमायितमलगदेशवकृष्णपद्वाय देव वशं ज्योति तथा श्रीराजते सर्वेरसुरे विनेतां नित्यां तां कृष्णां सिंहे शनिपाते सिंह भगवतं तद्वा कृतं तां धामिका ओम सज्जिमाकरणप्रणस्वरणसावणिकवटदेवात्मे देशं निसंवसेनं धर्मलोचनमोक्षाणां शाश्वतसे दुर्गार्पणमस्तु ध्यानं। ॐ ध्यायेयं रत्नपीठे शुककल्पटतं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाग्रीं सरोजे शशिकलधरां वल्लकीं वादयन्तीं कलाबद्धमां नियमितवलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शक्तपात्रां मधुरमधुमदां चन्द्रगोदवासिबालां। ॐ ऋषिरुवाच परिवारिता। मरदाम्बिके रमनिशं पुराश्रयामि। ओम राजा वाचरितमात्मा भगवान भवदाम देव्या च तमात्मप्रतिविजिताश्रम श्रोतमृतिविजय निवाते चकार शुभयत् कर्म निशमजादिको मनर्षिवाच चकार कर्मत्रमतिविजय निवाते शुभासरण शुभजाते श्वन्य सुजावे हने मानमासन विलोक्यामर्षपदमभ्यधामि शुभपदपगया सुरसेनया सचिदोदरण देवी शूला पृथ्वी शांता शांता ओम ध्यानम ओम बालरविद्युते बिंदु किरीटां तुङ्गकोचानयनात्रय युक्तां स्मेरमुखीं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेश। ओम ऋषिर्वच देव्याहते तत्र महासुरेन्द्रे इन्द्रासुरवनिं पुरोगमस्तां कात्यायनीं तुष्टुगुरिष्ठलाभा विकाशे भक्तब्ज विकाशिताशं देवी प्रपन्नाति हरे प्रसीद प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्व त्वामीश्वरि देवी चराचरस्य आधारभूता जगतस्त्वमेका माहि स्वरूपेण यदस्थितासि अपं स्वरूप स्थित्या त्वयैतत् दाप्यायते कृत्स्नमलङ्घ्य वीर्ये त्वं वैष्णवी शक्तिरानन्दवीर्या विश्वस्य बीजं परमासि माया समोहितं देवी समस्तमेतत् त्वं मे प्रसन्ना विमुक्तिहेतु विद्या समस्तास्तव देवी भेदा स्त्रिया समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयैतत् काते स्तुतिस्तव्य परापरोति सर्वभूतादा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुतया स्तुत्येका भवन्तु परमोक्त्या सर्वस्य बुद्धिरूपेण जनश्रुतिसंस्थे स्वर्गापगते देवी नारायणी नमस्ते। कलाकाशादिरूपेण प्रणवप्रदायिनी विश्वस्वप्रदोषक्ते नारायणी नमस्ते। सर्वमङ्गलमङ्गल्ये शिवे सर्वादशाधिके शरणत्र्यम्बके गौरी नारायणी नमस्ते। सृष्टिविनाशानां शक्तिभूतेस्नात्रे गुणास्ने गुणमये नारायणी नमस्ते। शरणागत दीनाथ परित्राणपरायणे सर्वस्यार्तिरे देवी नारायणी नमस्ते। हंसशक्ति महानते ब्रह्माणि रूपधारिणे घोषामचरिके देवी नारायणी नमस्ते। नमस्ते मयूरकुलप्रभृते महाशक्ति दैनिके गौमारूप संताने नारायण नमस्ते। शंखचक्रधाशानि गृहीत ब्रह्मादे प्रसीद वैष्णवी रूपे नारायण नमस्ते। गृहीतोग्र महाचक्रे दशोदिवसंधरे वरारोपणे शिवे नारायण नमस्ते। सिंहरूपे नवग्न हतमृतमे त्रिलोकत्राण सहिते नारायण नमस्ते। किरीटिनि महापजे सहस्रनेमोज्ज्वले प्रेतप्राण हरे चन्द्रे नारायण नमस्ते। शिवदूति स्वरूपेण हतदति महाबले घोरूपे महारावे नारायण नमस्ते। दशकरालवदने शिरोमालभूषणे चामुण्डे मधुमते नारायण नमस्ते। लक्ष्मीलज्जे महाविद्ये षष्ठे पुष्टिसुते ध्रुवे महारात्रि महाविद्ये नारायण नमस्ते। मेधदस्ति वरे भूति भवदामसे नित्ययतितं प्रसीदेशे नारायण नमस्ते। तदवसरूपे सर्वेश सर्वशक्ति समन्विते वैभस्राय नो देवी दुर्गे देवी नमस्ते। एतद्देवतनं सौम्यं लोचयन्त्रे पुष्टं पादं सर्वभीदेव कातनि नमस्ते। ज्वराकलाल मध्यग्रम शेषासुरसुदनं त्रिविलं पादुनो वेद्रभद्रकाली नमस्ते। यस्य तेजांसि स्वनिनापुर्या जगत्सा घण्टा पादुनो देवी अभिप्रसदानि वा आसुराश्रीवसा पङ्कजचितस्त्रिकृजला शुभाय खड्गो भवतो चण्डिकेतं नतावयम्। रोगानाशेषान् पहंसि तुष्टा रुष्टा तो कामान् सकलानभीष्टान् त्वामाश्रितानां विपनराणां त्वामाश्रिताया शरणं प्रयन्ति। एतत्कृतं यागदनं त्वया धर्मान् द्विषां देवी महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वा प्रकरोति कन्या वेद्यासु शास्त्रेषु विवेकदीपे स्वादेषु वाक्येषु च कद्वदन्ति। रक्षांसि यत्रो ईशाचनागा यत्र बलानि यत्र दावनलो यत्र तथाब्दे मध्ये तत्त्वं परिभासे विश्वं विश्वेश्वरी त्वां परिभासे विश्वं विश्वमिकाधारयसि विश्वेश्वरवन्द्या भवति भवन्ति विश्वासयाये त्वयि भक्ति नम्रा देवी प्रसीद परिपालय नोरिभीते नित्यं यथा सुरवराधतुरेव सद्यः पापानि सर्वजगतां वशमं नयासु उत्पादपाकजनितां समहोपसर्गान् प्रणतानां प्रसीदं देवी विश्वान्तिहारिणी त्रैलोक्यवासिनां जे लोकानां वर्धा देवी उवाच भर्ताब्जुर्गणामि परम यमणसिद्धं प्रयच्छामि जगदानुपकारकं देवाजो सर्वाबाधा प्रश्मणं त्रैलोक्य सकलेश्वरी एवमेव त्वया कार्यम् अस्मद्वैर्विनाशं देव्युवाच वै वसुन्धरे प्राप्ते अश्वांशुभयोगे शुम्भशैवानामद्वत्स्यदेवांसुरो नन्दगोपगृहे जात यशोदाकर सभा ततस्तौनाश ईशां विद्यार्थ निवासिनी पुनर्विदे रौद्रेण रूपेण पृथिवीतले आवतरण ईशां विरुचितं सदानुवान् वाक्यन्ता च दानुगण विरुचितं मासुरान् रक्तदन्ता भविष्यति दाढिं कुसुमं वा ततो मां देव दास्वर्गे मन्दिरोच्यमान वा समन्तं हरिष्यति सततं जन्मगन्धिकां भूयशत भाषिका पुनः वृषभः इंद्राणं निरीक्षयामि यर्मणि युदेशते मया सदाक्षितिमां तदा तथा महिलां लोके मातृदेशमन्वयि हरिष्यामि सुराघाकिर अभिषेकप्रणधारकैः शाकप्रदे वैज्ञातधारायासम्यम्भवि तत्रैव च देशां दुर्गाय महासुरां दुर्गादेवी विज्ञान धर्मेण वशुदे प्रशान्ता अभिमं रूपं कृता हिमाचले अचान्यपक्ष एषां मध्यान्तराणकारणात् तथा मम सर्वे सरस्वती भीमादेवी विज्ञातं धर्मेण वशुदे निधर्मका त्रैलोक्य भावदं वशुदे तथा ब्राह्मणं गुरुं कृता सिंहेणं त्रैलोक्य हृदय अतिशय महासुरां ब्राह्मणस्य मामलोका दासुं सर्वदा इदमिदाय बाधा धर्मदा भजति तदा देव्या विजय संजय ओम सदस्य मार्गणे प्रणसावनिके मनते देवान दिवसति नामेकादशोत्सव श्री दुर्गार्पणमस्तु ध्यानम् ओम विद्युदाम समप्रभा मृगपदे स्कन्दस्थिता मीषणा कन्यावीघरबालखेटविरस हस्ताभिरासेविताम् हस्ते शाकरासिकेटविश्वा चापगुणां तर्जनी बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देव्यवच हेमिद्वैशमामृतं दोषितसमयदा तुलसां सकलां बाधां नाशयिष्यामि षट्सं मधुकैटं नाशां च महिषासुरघातनं कीर्तयिष्यति एतदो शम्भयोः नवम्यां जयगजेतसः न श्रोष्यति च ये भक्ता मम माहात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृतं न चापदः भविष्यति न दारिद्र्यं न चैव श्रीयोजनं वशदृतमभयं दश दशतवनराजधानसत्रानन्दयोगग्रहसंभविष्यति तस्मान्वै धर्माहात्म्यं पठितं समाहिते श्रोतव्यासता भाग्या परं स्वस्तिनमिदम् उपसर्गान् शेषांस्तो महामारी सद्भावं ददाति महात्म शम्यन्वाजितत् पठते सम्यक् नित्यमायतने महासदां तत् भोजामि सारदुत्तरमेस्तं बलिप्रदाने पूजायां बलिकार्यं भवसर्वचरितमचारं च जानदा जानदा भावि बलिपूजता कृतं प्रतीक्षामि अमृता वाण्यं तथा कृतं शरत्काले महापूजा क्रियते च वर्षिकी तस्य अनुपमितं महात्मं श्रुतापति समविदाश्रमपादामि नमोत सुधस्सानि धर्मनुषमुद्रजाधेन विशुद्धेन सञ्च श्रुत्वा मयितं महात्मं तथा चतुर्दशवापराक्रमं च यतेषु जातेन प्रभवान् हरिपासं च अम्यान्ते कल्याणं पदते नन्दते च कुलमुंसां महात्मं शृणुतां शान्तिकर्मणि सर्वदा तदस्व श्रुतं हरति पापानि तथा रोग्यं रचते रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम न युद्धेषु चरितां जन्मे रुच्यते निबर्हणं कस्मचित् भयं भयं वंशां न जायते युष्माभिसदयो यस्य ब्रह्मशिविकृतः ब्रह्मणा जगदादासो व्रजति स्वामधे। रण्ये प्रान्तरे च वापितावाग्निपरिवर्त दस्युभिर्वरुधा शून्ये क्रीतो वाभिशत्रुभिः यातो वा वने वा वनस्तिभिः राख्यकृतेन जाग्यप्तो पद्यमतिकृतोऽपि वा अजाकृतो वा भाते सदा भूते मानवे नपदसु चापि शास्त्रेषु शग्ने सर्वपदासु घोरासु वेदना भृतोऽपि वा स्मरण्मेद चरितं नृणं चरिसङ्गणा महद्प्रभात् सिंहादय दशो वर्णसदा दूरादे भ्रायन्ते स्मरणात् चरितं मम। ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका जडविक्रमा पश्यतामेव देवानां पुत्रे भद्रध्यत तेऽपि देवान् रतङ्गा स्वाधिकारिता पुरा एकभागवया सर्वशक्तिनिधार्य नित्याचं दिव्या निधे शुम्भे देवनुगुणिधि जगद्विध्वंसिनि तस्मिन् तस्महुग्रतिर्विक्रमे निशुम्भे च महावीर्ये शेषा पातालमयो एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कृते भूप जगद परिपालनं तस्यैतैधर्मोयते विश्वं सैवर्षु विश्वं प्रसूयते सा च विज्ञानं दृष्टा हृदिम्रेचते व्याप्तं सकलं ब्रह्माणं जनेश्वर महाकाले महाकाले महामणिस्वरूप्या शैवकाले महामारे शैवश्रीभवति च श्रीं करोति भूतानां शैवकाले सनातनी भावकारिणां शैव लक्ष्मीमिति पदाग्रहे शैव भविता लक्ष्मीविनाशोऽभिजायते असम्पूजिता पुष्पे धूपगन्धादिविद्धा गन्धादिविद्धं पुत्रं च मतिं धर्मे गतिं शुभां। ॐ स्वस्ति मार्गणे प्रणसावणिकवन्दिते देवी महात्म्य फलसिद्धि नाम सहस्रोत्सव श्री दुर्गार्पणमस्तु। ॐ बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां पाशाङ्कुशवराभीति धारयन्तीं शिवां भजे। ॐ ऋषिरुवाच ॐ एतदिदं भूप देवी महात्ममुत्तमम् एवं प्रभावा सा देवी ययेदं धार्ये जगत् क्रियते भगवद्विष्णुमाया क्रिया तमेष वैशश्च दैवानि विघ्ना मोह्यन्ते मोहिता चैव मोहमेषन्ति च परे कामवै महाराज शरणं परमेश्वरीं आराध्या शरणं भोगस्वर्गापरिदा। मार्कण्डेयवाच इति तस्य च श्रुत्वा सुरदासरणाधिपा प्रणिपत्य महाभागं तमशिं सुसितव्रतं निर्मिणोति महत्त्वेन राज्यापर्णेन च एकांशतपसे स च विश्वमामुने सन्दर्शनार्थमम्बाय नदी परिसस्ता स च वशतपस्देवे देवी शुद्धं परं जपन् तव तस्मिन् पुलिने देव्या कृत्वा मूर्तिमहिमयी हरणां च कृतोस्तस्या पुष्पधूपाग्निर्पणैः निराहारदाहार धर्मरस्कौ समाहितौ ततस्तौ बलिं चैव निष्कर्तशिगुक्षिताम् एवं समाराधयस्तस्त्रीभिर्वर्षेधात्मनो परितुष्टा जगद्धात्री प्रत्यक्षं प्राचण्डिका देव्युवाच यत् प्रार्थते त्वया भूप त्वया च करुणन्दन मत्तत् प्राप्यतां सर्वं भर्तृता ददामि तत्। मार्कण्डेयोवाच ततो राजा भाभ्यर्जनजन्मनि अत्रैव च निजं राजं शत्रुबलं बलात् शोभेव ततो ज्ञानमप्रे निर्भिन्नमानस मेतहमिति प्राज्ञसंगं श्रीकारकं देव्योवाच स्वल्पेन विनिपते स्वराजं प्रस्ते भवान् हत्वा सम्प्राप जन्म देवादुसा सा मणिको नाम मनुर्भवान् भविभूषिते वैश्वरतो यश्च वरस्मत्तं विवाञ्छितः तं प्रियचां संसिद्धे तव ज्ञानं भविष्यति। मार्कण्डेयवाच इति दत्त्वा देवर्देवी दाभिलषितं वरं भगवान् दास्यते भक्त्या दाभविष्यता एवं देव्या वरं सुरद एवं देव्या वरं सुरद क्षत्रियशव सूर्या जन्म समासाद्य सावण्येन भवतारः क्लिङ्गो स्वस्ति श्री मार्कण्डेय प्रणसावण्यकमनुदे देवी महात्म्य वरप्रदानं नाम त्रयोदशोत्सव श्री दुर्गार्पणमस्तु। ॐ अस्य श्रीनारायणमन्त्रस्य ब्रह्मविष्णुरुद्रा ऋषयः गायत्री अनुष्टुप छंदांसे श्री महाकाली महालक्ष्मी महासर्व देवता ऐं बीजं ह्रीं शक्ति क्लीं कीलकं श्री महाकाली महालक्ष्मी सरस्वती प्रीत्यर्थे जपे विनियोगः ब्रह्म विष्णु ऋषिभ्यो नमः शिरसि गायत्री अनुष्टुप छंदभ्यो नमः मुखे महाकाली महालक्ष्मी सरस्वती देवताभ्यो नमः ऐं बीजाय नमः गोये हस्तप्रक्षालनं ह्रीं शक्ति नमः पादयोः ह्रीं कीलकाय नमः नाभौ ऐं ह्रीं चामुण्डाय विच्चे ॐ ऐं अंगुष्ठाभ्यां नमः ह्रीं ॐ ह्रीं दर्शनेभ्यां नमः ॐ क्लीं मध्यमाभ्यां नमः ॐ चामुण्डानामिकाभ्यां नमः ॐ बीजकृषिकाभ्यां नमः ॐ ऐं ह्रीं चामुण्डाभिषेकर्तृष्ठाभ्यां नमः ॐ ऐं हृदयाय नमः ॐ ह्रीं शिरसे स्वाहा ॐ क्लीं शिखाय वषड ॐ चामुण्डाय कवचाय ॐ विद्यनददाय वषड ॐ ऐं ह्रीं चामुण्डाय विजस्त्राय वषड ॐ ऐं नमः शिखायां ॐ ह्रीं नमः दक्षिणनेत्रे ओम क्लीं नमः नेत्रे ओम जां नमः दक्षिण कर्णे ओम हुं नमः कर्णे ओम डां नमः दक्षिण नासापुटे ओम यं नमः नासापुटे ओम नमः मुखे छें नमः गोये व्यापकम ओम। ओम ऐं प्राच्यै नमः ओम ऐं आग्नेयै नमः ओम दक्षिणाय नमः ओम नैऋत्यै नमः ओम क्लीं प्रतीच्यै नमः ओम क्लीं वायव्यै नमः चामुण्डवतीच्यै नमः चामुण्डेश्वर्यै नमः ओम ऐं चामुण्डाय विजय ऊर्ध्वाय नमः चामुण्डाय विजय भूम्यै नमः। खड्गां जागृगणेषु चापपरिहार शूलभूषुण्डीं शिरां शङ्खां सन्दधते करे श्रीनयनां सर्वाङ्गभूषावृतां। सेवे महाकालिका यामास्तौस्वभिदे हरौ कमलजो हन्तु मधुं कैटवम् अक्षसहकरशुं गदेषु कुलिशं पद्मां धनुष्कुण्डिकां दण्डां शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनम् शूलं पाशसुदर्शने च ददतीं आश्रय प्रसन्नाननां सेवे शैलवमर्दनीमिमां लक्ष्मीं सरोजस्थितां घण्टाशूलयदानिशङ्गमुसले चक्रं धनुसायकं हस्तां ददतीं घनान्तविलस शीतांशुतुल्यप्रभां गौरी देयसमुद्भवां त्रिजगदा माधारभूतामहा पूर्वामात्र सरस्वती मनुभजे शुभादिदेवी। ओम ऐं लक्ष्मालिकायै नमः ओम महामाय महामाय सर्वशक्तिस्वरूपिणे चतुर्वर्गेश्वरी सदा ओम अविघ्नं कुरु मालेदं गृह्णामि दक्षिणकले जपकाले सिद्ध्यर्थं प्रसीद मम सिद्धये ओम अक्षमालाधिपते सिद्धिं देहि देहि सर्वसाधिनी साधय साधय सर्वसिद्धिं परिकल्पय परिकल्पय मे स्वाहा। ओम गं गणपतये।